अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखाः वार्ताः। गृहमन्त्री अमित शाहः त्रिदिनात्मिकीं यात्रामुद्दिश्य पश्चिमबङ्गालं गतः। असौ तत्र सीमसुरक्षायाः करिष्यति समीक्षां। कोलकातानगरस्य सिलीगुडीति स्थले गृहमन्त्री करिष्यति विकासपरियोजनानाम् उद्घाटनम्। देशे प्रथमं तावत् वैयक्तिकरीत्या विकसितस्य ऑर्बिटल क्लास रॉकेट विक्रम-1 इत्येतस्य उपग्रहस्य प्रथमम् ऐतिहासिकं परीक्षणपरम् उड्डयनमद्य श्रीहरिकोटा स्थितात् सतीश धवनान्तरिक्षकेन्द्रात् समाचर्येत प्रक्षेपणम्। ज़ान्ज़िबार् इत्येतस्य द्वीपसमूहस्य राष्ट्रपतेः अथ रिवोल्यूशनरी काउन्सिलिंग इत्येतस्य अध्यक्षस्य डॉक्टर हुसैन अली इत्येतस्य मिनी भारतीय आधिकारिक यात्रा अस्ति प्रवर्तमाना। उपराष्ट्रपतिपदासीनया विदेशमन्त्रिणा च समं नेतृद्वयस्य स्यात् मेलनम्। भारत तंजानिया सम्बन्धानां भविष्यति अत्र समीक्षा। संयुक्तराज्य अमेरिका देशेन अनुक्रमं सप्तमे दिने ईरान देशमालक्ष्य कृतानि आक्रमणानि। ईरान देशेनापि प्रदत्तं प्रत्युत्तरं। तावत् बहरीन इत्यत्र संयुक्तराज्य अमेरिकायाः ड्रोन डिपो एआई सेंटर इत्येतयोः ध्वंसनस्य प्रदत्तम् उत्तराधिकारपरं वक्तव्यम्। अपि च जपान बैडमिंटन ओपन इति प्रतियोगितायाः निर्णायके चक्रे स्थानं सुनिश्चेतुं पीवी सिन्धु इत्येतस्याः दृष्टिः। उपान्त्यचक्रे अद्य चीन देशस्य चेन युफेई इत्येतया समं स्यात् तदीयां सामुख्यम्। साम्प्रतं वार्ताः विस्तरेण। हरियाणा राज्यस्य जींद जनपदे प्रधानमन्त्री नरेन्द्र मोदी देशस्य प्रथमस्य ग्रीन हाइड्रोजन इत्येतस्य शक्तियुतस्य रेलयानस्य सञ्चालनार्थं गतदिने हरितध्वजां प्रदर्शितवान्। हाइड्रोजन ट्रेन इत्येतस्य परिचालने आरब्धे सति प्रधानमन्त्री उक्तवान् यत् विश्वे केवलं 3 एव देशाः सन्ति यत्र हाइड्रोजन सञ्चालितं रेलयानं चलति। भारते एतस्य आरम्भः वस्तुतः गर्वविषयः अस्ति। आगामिनिकाले अनुसन्धानेन नवोन्मेषेण वा एषः प्रविधिः इतोपि लाभप्रदः सुलभः च भवेत् तदर्थं प्रयासः करिष्यते इति। आज जिंद से सोनीपत के बीच हाइड्रोजन ट्रेन चली है। अभी ये सफर 90 किलोमीटर का है। अभी दुनिया के 3 या 4 देश ही हैं जिनके पास हाइड्रोजन ट्रेन चलाने का सामर्थ्य है। और जिन देशों में अभी ऐसी हाइड्रोजन ट्रेन भी चल भी रही है वहां बहुत शुरुआती दौर में है। साथियों, जिंद से सोनीपत को चलने वाली हाइड्रोजन ट्रेन दुनिया की सबसे ताकतवर हाइड्रोजन ट्रेन है। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी चण्डीगढ़ इत्यत्र 4,50 कोट्यधिकरूप्यकाणां विकासपरियोजनानां शुभारम्भं शिलान्यासं च कृतवान्। एताः परियोजनाः स्वास्थ्य सेवा शिक्षा मार्गावसंरचनाभिः सम्बद्धाः सन्ति। प्रधानमन्त्रिणा चण्डीगढ़ इत्यत्र पोस्ट ग्रेजुएट इंस्टीट्यूट ऑफ मेडिकल एजुकेशन एंड रिसर्च इत्यत्र विशिष्टकेन्द्रयोः अपि उद्घाटनं कृतम्। सहैव प्रधानमन्त्री आयुष्मान भारत स्वास्थ्य अवसंरचना इत्याख्यस्य अभियानस्य अन्तर्गतं 1,100 रोगिशय्या समन्वितस्य अत्याधुनिकस्य क्रिटिकल केयर ब्लॉक इत्याख्यस्य प्रखण्डस्य आधारशिला स्थापिता। चण्डीगढ़ इत्यत्र शैक्षणिक संस्थानैः सम्बद्धानाम् अनेकासाम् आधारभूत परियोजनानाम् उद्घाटनं शिलान्यासम् असौ विहितवान्।
मोहाली जनपदे IT सिटी इत्यत्र कुरालीपर्यन्तं निर्मितस्य ग्रीनफील्ड राजमार्गस्य अपि उद्घाटनं प्रधानमन्त्रिणा कृतम्। स्वीये सम्बोधने प्रधानमन्त्रिणा मोदिना भारतस्य दृढस्य चिकित्सा सेवागतस्य अवसंरचनाक्रमस्य उल्लेखः कृतः। अथ सः उक्तवान् यत् देशः अस्यां दिशि सततम् अग्रेसरम् अस्ति इति। आज कितने ही देशों से लोग गंभीर बीमारियों के इलाज के लिए भारत आते हैं। भारत मेडिकल टूरिज्म का बड़ा डेस्टिनेशन बनकर उभर रहा है। साथियों, ये बदलाव पिछले 12 वर्षों की ईमानदार कोशिशों और नीतियों का परिणाम है। 12 साल पहले हमने संकल्प लिया था, हमारे देश के लोग स्वास्थ्य सेवाओं के अभाव में नहीं जिएंगे। हमारे देश के लोगों को इलाज की बेहतर सुविधाएं मिलेगी और कम कीमत में मिलेगी। प्रधानमंत्री नरेंद्र मोदी पंजाब राज्यस्य जालंधर स्थले 5,500 कोटि रूप्यकात्मिकानां परियोजनानां शुभारम्भं शिलान्यासं च कृतवान्। 20 राज्येषु विद्यमानानि 75 संख्याकानि अमृत भारत स्थात्राणाम् उद्घाटनमपि अत्रैव सम्मिलितमस्ति। जालंधर कैंट इत्येतत् समेत्य एतेषां 75 संख्याकानां पुनर्विकसितानां रेलस्थात्राणां विकासे प्रायः 15.5 शताधिक कोटि रूप्यकाणां व्ययः अभवत्। सम्प्रति एतानि रेलस्थानकानि आधुनिक सुविधायुतानि कृतानि सन्ति। रिक्थमपि विकासः अपि इत्यनया भावनया पुनर्विकसितेषु एतेषु रेलस्थानकेषु स्थानीय संस्कृतेः रिक्थस्य च वास्तुकलायाः प्रदर्शकानि तत्त्वानि सम्मिलितानि सन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः श्वः आरभ्य 7 दिनानि यावत् मोल्दोवा, उत्तरवर्ती मैसेडोनिया, रोमानिया इति देशत्रयस्य राजकीययात्रायां भविष्यति। विदेशमन्त्रालयस्य अनुसारं राष्ट्रपतेः एषा यात्रा यूरोपवर्ती देशैः समं व्यापार, प्रौद्योगिकी, पर्यटनक्षेत्रेषु सहयोगं सुदृढयितुं महत्त्वपूर्ण पदक्रमेत्वेन भविष्यति। निजयात्रावधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मुः तत्र मोल्दोवा इत्येतस्य देशस्य राष्ट्रपतिपदासीनया माया सेंडू इत्येतया समं सम्मिल्य प्रतिनिधिमण्डलस्तरीयां वार्तां समाचरिष्यति। एतदतिरिच्य राष्ट्रपतिवर्या मोल्दोवा देशस्य प्रधानमन्त्रिणं संसदः अध्यक्षं च मिलिष्यति। केन्द्रीय गृहमन्त्री अमित शाहः पश्चिम बंगाल राज्यस्य 3 दिवसीये प्रवासे अस्ति। अत्रावधौ गृहमन्त्री पश्चिम बंगालस्य तत्र उत्तरभागे अनेकेषु महत्त्वपूर्णकार्यक्रमेषु सहभागितां कुर्यात्। असौ जुमागाच् इत्यत्र सीमा सुरक्षाबलस्य 18 बटालियन् इति गणस्य सीमवर्तिनः स्थात्रस्य अपि अवलोकनं कुर्यात्। तत्रैव असौ सीमसुरक्षाबलस्य वीरैः सह संवादं विधाय प्रहरी सम्मेलनमपि सम्बोधयेत्। एतेन सहैव अमित शाहः वृक्षारोपणाभियाने अपि सम्मिलितः भवेत्। गृहमन्त्री तत्र अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासमपि कुर्यात्। ततः परम् अमित शाहः सिलिगुडी स्थिते उत्तरकन्या इत्यत्र उच्चस्तरीयानाम् उपवेशनानाम् अध्यक्षतां कुर्यात्। सायं च असौ कोलकाता नगरं गच्छेत्। रविवासरे च गृहमन्त्री राज्यस्य विधिव्यवस्थास्थितौ उपवेशनं करिष्यति। अथ राष्ट्रिय पुस्तकालये नवनिर्मितस्य शब्दसङ्ग्रहालयस्य अपि उद्घाटनं करिष्यति इति। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः RSS at 100 एक सदी संकल्प की इत्येतत् पुस्तकं विमोचितवान्। अत्रावसरे रक्षामन्त्री राजनाथ सिंहः, दिल्ली विधानसभायाः अध्यक्षः विजेन्द्र गुप्ता अथ अनेके गणमान्याः अतिथयः समुपस्थिताः आसन्। समारोहे पुस्तकस्य लेखकः श्याम जाजू इत्येषः विशिष्टातिथीनां स्वागतं सम्मानं च कृतवान्। कार्यक्रमं सम्बोधयन् उपराष्ट्रपतिः कथितवान् यत् राष्ट्रिय स्वयंसेवक संघस्य स्वयंसेवकाः निजसेवाकार्यैः समाजे उत्कृष्टतां प्रदर्शितवन्तः। प्रथमवारं वैयक्तिकरीत्या विकसितस्य ऑर्बिटल क्लास रॉकेट विक्रम 1 इत्येतस्य उपग्रहस्य प्रथमम् ऐतिहासिकं परीक्षणपरम् उड्डयनम् अद्य जायेत। श्रीहरिकोटा स्थितात् सतीश धवनान्तरिक्ष केन्द्रात् प्रक्षेपणम् एतत् समाचर्येत।
अवधानयोग्यम् एतदस्ति यत् प्रथमवारं कस्यापि नैजेन भारतीयसमवायेन समग्रतया संरचितः विकसितः च ऑर्बिटल श्रेणीगतः रॉकेट इति प्रक्षेपकः भारतीयधरातः उड्डयनप्रयासं कुर्यात्। अभियानस्य नाम आगमन इति स्थापितमस्ति। रक्षामन्त्रिणः राजनाथसिंहस्य अध्यक्षतायां गतदिने नवदिल्लीस्थिते कर्तव्यभवने मन्त्रिसमूहेन समं महत्वपूर्णम् उपवेशनं समाचरितं गतम्। संसदः आगामि सत्रम् अभिलक्ष्य प्रशासनस्य रणनीतिनिर्माणाय समाकारितं गते उपवेशने अत्र गृहमन्त्री अमितशाहः, स्वास्थ्यमन्त्री जेपी नड्डा, संसदीय कार्यमन्त्री किरेन रिजिजूः, शिवराजसिंह चौहानः अथ अनेके अन्ये च मन्त्रिणः सम्मिलिताः अभवन्। अवधेयं यत् संसदः प्रावृट्सत्रं जुलै मासस्य 20 दिनाङ्कतः समारभते। एतस्मिन् उपवेशने तदीये विषये एव कार्याचरणम् अभवत्। विदेशवार्तायां जंजीबार इत्येतस्य द्वीपसमूहस्य राष्ट्रपतेः अथ लिवोन्यूशिरी काउंसिल इत्येतस्य अध्यक्षस्य डॉक्टर हुसैनी अली म्विनी इत्येतस्य भारतीया आधिकारिकयात्रा प्रवर्तमाना अस्ति। उपराष्ट्रपतिना विदेशमन्त्रिणा च समं नेतृद्वयस्य मेलनं स्यात्। अत्र क्रमे भारत-तंजानिया सम्बन्धानां समीक्षा जायेत। एतस्याः यात्रायाः अवधौ राष्ट्रपतिः म्विनी इत्यसौ चेन्नई इत्यत्र आयोजिते IIT मद्रास इति संस्थायाः 63तमे दीक्षान्तसमारोहे मुख्यातिथिरूपेण सम्मिलितः जातः। डॉक्टर म्विनी इत्यसौ IIT इति संस्थायाः मद्रास परिसरस्य रूपरेखामपि प्रकाशितवान्। खेलवार्तायां वारद्वयम् ओलम्पिक पदं समर्जितवती PV सिन्धुः अद्य जपान बैडमिण्टन ओपन इति प्रतियोगितायाः निर्णायके चक्रे स्थानं सुनिश्चेतुं सजवं प्रयासं कुर्यात्। एतस्याः स्पर्धायाः उपान्त्यचक्रे PV सिन्धु इत्येतस्याः अद्य चीन देशस्य चेन युफेई इत्येतया समं सामुख्यं भवेत्। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावली कार्यक्रमः अद्य सायं 7:30 DD न्यूज़ वाहिन्याम् अर्थात् अत्रैव प्रसारितः भवेत्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः अर्थात् रविवासरे प्रातः 7 द्रष्टुं शक्नुवन्ति। पश्यन्तु कार्यक्रमेण सम्बद्धं प्रचारचलचित्रम् एतत्। वार्तावल्याः अभिनवः अङ्कः यत्र स्यात् यथा पूर्वं सुभाषितम् निश्चलं मनः। रथयात्रा सम्बद्धं विशेष प्रतिवेदनम् अथ अवधानविद्या रहस्योद्घाटकं साक्षात्काराङ्कनम्। जम्बूफलानि पक्वानि पतन्ति विमले जले कपिकम्पितशाखाभ्यां गुलुगु गुलुगु गुलु इति। ततः जगन्नाथभक्तिप्लाविता सङ्गीतनिर्झरी अपि। नाथमहं भजामि। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।